अस्तु अत्र केनापि पृष्टं वा कस्यापि प्रश्नः आसीत् वा? So anyone who was asking, Can you please explain that in English once? which one? That prayungte. Prayungte, prayunjate, prayunjate. This is the word. This is the three forms. Right. In the Bahuvachana, there is no akara before the te. Prayungte. So there is. It has to be. It cannot be makara here. Prayunjamana na bhavet tatra. Okay. So like in one ja will come. अत्र प्रयुञ्जाना इति भवति. प्रयुञ्जान इति प्रातिपदिकं. यदा स्त्री लिंगे भवति चेत् प्रयुञ्जाना. How ja will come there? So आन इति आकारान्त अस्ति खलु. आकारान्त अस्ति चेत् आ तो आगच्छति एव. छात्रः सम्यक् अधीयते, उत्तमान् अंकान् प्राप्नुवन्ति. अत्र पश्यन्तु के उत्तमान् अंकान् प्राप्नुवन्ति. So who is the karta here? Who is the doer here? उत्तमान् अंकान् के प्राप्नुवन्ति? छात्राः प्राप्नुवन्ति खलु. So both are in the prathama vibhakti. सम्यक् अधीयाना छात्र. अत्र अधीयते इति क्रियापदस्य शानजन्तरूपं वक्तव्यम्. अधीयते, अधीयाते, अधीयते. छात्राः बहुवचने एव अस्ति. छात्राः अधीयते. दिस् इस् सेल्फ बहुवचन. सो अधीयते, अधीयानाः, अधीयानाः छात्राः. Because it is a bahuvachanam, adhiyana shabda will always follow the kriya, the karta. Bahuvachane asti chet tasya bahuvachane prayogah bhavati. Adhiyanaah chhatraah. Samyak adhiyanaah chhatraah uttaman ankan prapnuvanti. Samyak adhiyanaah chhatraah uttaman ankan prapnuvanti. Adhite, adhiyate, adhiyate. So there are three forms of the dhatu, kriyapada. Right. So adhiyate, for bahuvachana, mana should come, no? No. Adhite, adhiyate, adhiyate. Oh. नकार नहीं नास्ति न. नकार का क्या है? जब बहुवचने नकार यदि अस्ति चेत् मान भवति. अधीयन्ते अति स्यात् यदा भवति चेत् तर्हि अधीयमान भवेत्. परन्तु अत्र बहुवचने अधीयते इति. Like in the next sentence. Mute bhavantu. Like in the next sentence, bhashante. Bhashante. Here you see bhashante, there is a nakara in before the te. Right. So when there is a nakara, so here it will be bhashamana. Bhashamana will be a pratipadikam. Right. Now we have to see this particular visheshana qualifies what? Which noun? Which noun? Lalanaha is a kriyapadam, the karta. Lalana is a karta. Here it is in strilinga bahuvachana. So bhashana. Bhashamanaha. भाषमाणाः ललनाः अथवा सुंदरं भाषमाणाः ललनाः जनान् आकर्षन्ति. सुंदरं भाषमाणाः ललनाः जनान् आकर्षन्ति. अवगच्छति वा? But you said it is Strilinga, no? The subject karta is the Strilinga. So Bhashamana, Bhashamanaha is... Lata shabdasya bahuvachanam kim bhavati? Lataha, that I understand. But this Bhashamana
हाँ, will भाषमाणा be the will be what? will be the feminine form, right? भाषमाणा it is a feminine एकवचनम लता शब्द. Now तस्य बहुवचने किं? ललनाः बहुवचनम् okay. अस्ति. So तो भाषमाणः. भाषमाणाः. Okay. So सुन्दरं सुन्दरं भाषमाणाः ललनाः. सुन्दरं भाषमाणाः ललनाः जनान् आकर्षन्ति. जनान् आकर्षन्ति. Okay. Got it. कृपया नत्व के बारे में बताइए ना, भाषमाणाः कैसे होता है? अच्छा, पहले से हमको फिर से जाना पड़ेगा. महोदय एकनिमिषं महोदय. तर्हि हाँ, तत्र वदतु. सुन्दरमपि न भवति खलु, सुन्दर्यः भवति खलु. नहीं, इसमें किसको सुंदरम मतलब क्या है? इसको जो अच्छा बोलते हैं वो, यहाँ पर सुंदरी को नहीं बोला हुआ है. मतलब इट्स नॉट अ विशेषण अच्छा. ऑफ ललना. जो अच्छा हाँ. बोलती है वो. अच्छा. It is तर्हि a सुन्दरम् इति कस्य विशेषण विशेषणमस्ति अत्र? जो अच्छा जनरली कोई विशेषण इसमें क्या है? जो अच्छा बोलने वाली जो लड़कियां हैं वो विशेषणार्थ भाषण. हाँ हाँ. इसमें आप देखिए अच्छा. कोई भी जगह पर हम लोग एग्जीबिशन में जाते हैं या कोई भी स्टॉल में अभी जाते हैं तो साधारण हाँ. रूप से लेडीज रहती हैं वहां पर और हाँ. अट्रैक्टिव लेडीज रहती हैं. तो हाँ. ललनाः सुंदरम भाषा मतलब अपने साथ में जैसे भी बैंक के अकाउंट करवाने जाओ या कुछ भी करवाने जाओ तो ऑलरेडी हाँ. वी कम अक्रॉस ब्यूटीफुल लेडीज, राइट? सो अच्छा. सुंदरम. और जो अच्छी तरह से बोलती भी है कि भाई अकाउंट हाँ. नहीं खुलवाना हो तो भी अकाउंट हम लोग खुलवा लेते हैं. क्रेडिट कार्ड भी लेके आते हैं. क्रेडिट कार्ड भी लेके आते हैं वो अलग से. सो दिस इज द रीजन ऑफ मार्केटिंग. सुंदरम भाषमाणाः ललनाः जलान् आकर्षन्ति. आमां सम्यक् सम्यक्. इदानीम् अस्य प्रयोगः कथं वर्तते पुनः एकवारं वयं पश्यामः. नौ बहुवचनान्तरूपाणि अत्र लेखितव्यानि रूपाणि खलु. भजमानः भक्तः अस्य बहुवचनरूपं कथं भवति? सुनीता महोदय वक्तुम् इच्छति वा? भजमानः भक्तः बहुवचनरूपम्. भजमानाः भक्ताः. उत्तमं. भजमानाः भक्ताः. उत्तमं. किंतु मम शंका अस्ति, कृपया बाद में बताएंगे क्या कि अभी बता भाषमाण दीजिए. ये अटकुपवांग नुम व्यवायेपि में तो बैठता नहीं है ना आकार जो है. क्यों नहीं तो बैठता है? प्राप्त हुआ शकार के बाद कौन से वर्ण आप अनुपूर्व करिए. शकार के शक- बाद मक है. हाँ. मकर आठ कुपवांग में मकार आता है. लेकिन मकार के आकार बाद फिर से स्वर है. स्वर तो आएगा ही. अट कुपवांग अट जो प्रत्याहार है उसमें तो अच आएंगे ही. अच्छा, वो आ भी आता है क्या? अट हाँ, में आ अच भी. में उसका आ और उसका प्लुत भी आएगा. मैं कंफ्यूज हुई, मैंने सोचा कि अगर अकार हो तो ही करना है. नहीं, अच में उसका तीनों स्वर आएगा. जैसे जिसका प्लुत भी है तो प्लुत भी गणने में आएगा. यदि उसका ह्रस्व है जैसे एकार है उकार है तो उसका ह्रस्व नहीं है तो उसको एकार और उकार को दीर्घ और प्लुत करेंगे. सभी जी, रूप जी. आएंगे उसमें. जी. अस्तु. रममाणं मित्रम्. रममाणानि मित्राणि. उत्तमम्. रमा भगिनी शोभमानः विद्यालयः. शोभमानाः विद्यालयाः. उत्तमं. शोभमानाः विद्यालयाः. लक्ष्मी वि भगिनी वक्तुमिच्छति वा? विद्यमानः छात्रः. विद्यमानाः छात्राः. उत्तमं. विद्यमानाः छात्राः. महालक्ष्मी भगवती प्रयत्नं करोति वा? क्षममाणा माता. अन्य कोऽपि मा वदतु. हाँ, कृपया. हाँ, वदतु. क्षममाणानां माता. हाँ, बहुवचने कर्तव्यम्. अन्य कोऽपि मा वदतु कृपया. महालक्ष्मी भगिनी बहुवचन. माता मातरौ मातरः. क्षममाणानां मातरः. क्षममाणाः मातरः. क्षममाणाः मातरः. उत्तमम्. गृह्णानः शिक्षकः. सत्यासी भगिनी.
गृह्णमाणा महोदय गृह्णानाः शिक्षकाः उत्तमं गृह्णानाः शिक्षकाः उत्तमं धन्यवादः जानानः अधिकारी जानानः अधिकारी ये नूतनाः सन्ति ते कृपया भागं वहन्तु कृपया नमस्ते महोदय नमस्ते संगीता भगिनी स्वागतम् जनानः अधिकारी अधिकारी अधिकारिणौ अधिकारिणः अतः जानानाः अधिकारिणः उत्तमं जानानाः अधिकारिणः उत्तमं धन्यवादः चिन्वाना सखी के वक्तुं के प्रयत्नं करोति अहं करोमि अहं महोदय नमस्ते का करोति कलामुरली हाँ कलामूर्ति हाँ वदतु चिन्वाणाः सख्याः पुनः एकवारं चिन्वाणाः कथम् अणकार कुतः आगच्छति अणकार तु न भवेत् खलु आम् आम् चिन्वानाः चिन्वानाः सख्यः सख्यः आम् महोदय चिन्वाणाः सख्यः मूर्धन्य षकार रेफ अथवा रकार अनन्तरं नकार भवति अथवा अनयोः मध्ये आट् कुप् वाङ् नुम् एते वर्णाः सन्ति अट् इति प्रत्याहारः अस्ति अच अधिकं हयवरट् हकार यकार वकार रेफ तथा आंग इति उपसर्ग ये वर्णाः सन्ति मध्ये तदा वयं तत्र णत्वं कर्तुं शक्नुमः चिन्वाना सखी चिन्वानाः सख्यः सख्यः इदानीं लक्ष्मी भगिनी वदामि महोदय सुब्बाराव महोदय भवान् वदतु कुर्वाणा कार्यकर्त्री कुर्वाणाः कार्यकर्त्र्यः कर्त्र्यः उत्तमं कार्यकर्त्र्यः जायमानं सस्यं क वदति जायमानं सस्यं अहं महोदय अभी मेघा खोडवे भगिनी वदतु ट्रै करोमि महोदय न मेघा भगिनी वदतु सर्वे तूष्णीं तिष्ठन्ति किमर्थं मेघा भगिनी वदतु जायमानं सस्यं जायमानं बहुवचनं कर्तव्यं जायमानं सत्यं जायमानं जायमानं अहं करोमि महोदय न एकवारं सा प्रयत्नं करोति किल सा प्रयत्नं करोति सस्यम् अस्य बहुवचनरूपं किं भवेत् फलं फले फलानि सस्यं सत्यं सत्ये सत्यानि सस्यानि सस्यानि न आगच्छति सस्यानि सस्यानि जायमानं वयं विशेष्य प्राप्नुवन्तः खलु इदानीम् अस्य विशेषणत्वेन कथं प्रयोगः भवेत् जायमानानि सस्यानि उत्तमं जायमानानि सस्यानि कुत्र क्लेशः आसीत् तत्र एक्चुअली मैं नपुंसकलिंगे वो आपने जब बोला फले फले फलम फले फले तभी मैं रिकॉल कर पाई हाँ मैं थोड़ा डिफरेंट मूड में थी कोई बात नहीं धन्यवाद अस्तु एतानि अभ्यासः अस्ति अहं प्रेषयिष्यामि गणे सर्वे अभ्यासं कुर्युः इदानीं वयम् एकः शब्दः प्रकाशमान इति शानजन्तशब्दः स्वीकुर्मः भिन्नेषु शब्देषु भिन्नेषु यदा विशेष्यः भवति तदर्थं कथम् अस्य रूपं भवेत् इति एकमेकं कृत्वा वदेयुः प्रकाशमान सूर्य रूपं कथं भवेत्
अहं वदामि वा महोदय? सुनीता भगिनी वदतु। प्रकाशमान सूर्यः। प्रकाशमानः सूर्यः। उत्तमं। प्रकाशमानः सूर्यः। इदानीं प्रकाशमान राज्ञी। अहं वदामि महोदय। हाँ वदतु। इदानीं सर्वे यदि वीडियो न उद्घाटयति कथम् अहं जानामि? सर्वे ये कोऽपि वक्तुं शक्नुवन्ति। राज्ञी। प्रकाशमाना राज्ञी। प्रकाशमाना राज्ञी। उत्तमं। नटराजन महोदय भवनं। प्रकाशमानानि भवनानि। हाँ, भवनम् अस्ति चेत् भवनं प्रकाशमानं भवनं। भवनं। नक्षत्राणि। नक्षत्राणि महालक्ष्मी भगिनी वदतु। प्रकाशमानानि नक्षत्राणि। प्रकाशमानानि नक्षत्राणि। उत्तमं। संगीता भगिनी वक्तुमिच्छति वा? दीपाः। प्रकाशमानाः दीपाः। उत्तमम् उत्तमं। कलामुरली भगिनी वा भ्राता ये अस्ति? कलामुरली भगिनी। हाँ बालौ। महोदय प्रकाशमानौ बालौ। दोषः अस्ति वा महोदय? न प्रकाशमानौ एव। अस्तु। किं जातमिति अहम् इदानीम् आशुतोष महोदय भवान् भागं वोढुम् इच्छति वा? प्रकाशमान कुण्डले। प्रकाशमानाः कुण्डले। कुण्डलं नपुंसकलिङ्गम्। प्रकाशमानानि कुण्डले। कस्मिन् वचने अस्ति? प्रकाशमाने कुण्डले। एस् थट्टे महोदया भगिनी वा? थट्टे देव्यः। प्रकाशमान देव्यः। प्रकाशमानाः देव्यः। उत्तमं। प्रकाशमानाः देव्यः। उत्तमम्। अत्र ये कोऽपि द्रष्टुमिच्छति? प्रकाशमानः सूर्यः, प्रकाशमाना राज्ञी, प्रकाशमानं भवनं, प्रकाशमानानि नक्षत्राणि, प्रकाशमानाः दीपाः, प्रकाशमानौ बालौ, प्रकाशमाने कुण्डले, प्रकाशमानाः देव्यः। इदानीं कान च यदा विशेषणत्वेन प्रयोगः भवति तर्हि सर्वासु विभक्तिषु भवति अस्य प्रयोगः। शिशु इति वयम् एकं पदं स्वीकुर्मः। तस्य पदस्य सर्वासु विभक्तिषु अयं प्रयोगः भवति। यदा शिशोः विभक्ति परिवर्तनं भवति तथा तस्य शानचन्तरूपं ये विशेषणमस्ति तस्यापि परिवर्तनं भवति। So much disturbance is coming. कृपया सर्वे म्यूट् भवन्तु। धन्यवादः। यदा शयानः शिशुः असति कर्तारूपेण प्रथमा विभक्तौ अस्य प्रयोगः। शयानं शिशुं मा उत्थापय। Don't awaken the sleeping child. शयानं शिशुं मा उत्थापय। शयानेन शिशुना सह कः अस्ति? शयानाय शिशवे स्वस्ति। स्वस्ति is something like a benediction, आशीर्वादम्। शयानात् शिशोः सुन्दरं किम्? What is better than a sleeping child? शयानस्य शिशोः माता गृहकार्ये निरता। So the child who is sleeping, his mother is busy in the गृहकार्यम् or housework. शयाने शिशौ अवधानं मास्तु। शयाने शिशौ अवधानं मास्तु। इदानीं रिक्तस्थानं पूरयत।
छात्रेभ्यः प्रमाणं पत्रं दीयते। अत्र स्पर्ध इति धातु अस्ति, स्पर्धते इति प्रथम पुरुष एकवचन रूपम्। इदानीम् अस्य प्रयोगः अत्र करणीयः। हाँ, सुनीता भगिनी वदतु। सुनीता भगिनी वदतु। स्पर्धमानेभ्यः छात्रेभ्यः प्रमाणपत्रं दीयते। स्पर्धमानेभ्यः छात्रेभ्यः प्रमाणपत्रं दीयते। अहं वदामि। हाँ, वदतु। कुर्दते कुर्वाणान् वानरान् कुर्दते पश्य। कुर्दते कुर्वाणानि करोति नथि। अच्छा, कुर्दमाणाः माणान् वानरान् पश्य। माणाः कथं? कुर्दमानान् कुर्दमानान् वानरान् पश्य। द्वितीया विभक्ति बहुवचनं। भगवन् राक्षसेभ्यः अस्मान् रक्ष बाधते। रमा भगिनी वदतु। भगवन् बाधतेभ्यः राक्षसेभ्यः अस्य आदौ किं करणीयम्? अत्र शानचन्तरूपं किं करणीयं? बाधते इति धातु अस्ति। बाधते रूपं किं? बाधेते बाधन्ते। तर्हि मकारस्य आगमः भवति अत्र। रूपं शानजन्तरूपं किम्? बाधमानेभ्यः बाधमानेभ्यः राक्षसेभ्यः अस्मान् रक्ष। Protect us from the rakshasa who is disturbing or putting a pause or something. शास्त्र संरक्षणार्थं विद्वद्भिः महान् श्रमः क्रियते। यतते विद्वानः यतते शास्त्र संरक्षणार्थं विद्वद्भिः महान् श्रमः क्रियते। वदामि महोदय। कः वक्तुमिच्छति? अहं सुब्बाराव। सुब्बाराव महोदय। शास्त्रसंरक्षणार्थं डैश विद्वद्भिः महान् श्रमः क्रियते। शास्त्रसंरक्षणार्थं यतमानद्भिः विद्वद्भिः महान् श्रमः। Kamini भगिनी, please let him try at least. पुनः एकवारं। शास्त्रसंरक्षणार्थं यतमानद्भिः। कथं मानद्भिः? यतमानाः विद्वद्भिः। विद्वद्भिः शब्दः अलग, इट इज अ डिफरेंट तकारांत शब्द, परंतु अत्र तो अकारांत रामशब्दवत्। यतमानः इति रामशब्दवत्। तृतीया बहुवचन कथं भवति? यतमानभ्यः। यतमानैः। शास्त्र संरक्षणार्थं यतमानैः। यतमानैः అంటే that means who is trying, who are trying. रामैः। राम शब्दवत्। रामेण रामाभ्यां रामैः। यतमानैः यतमानः यतमानेन। तृतीया विभक्ति वदतु। यतमानेन यतमानाभ्यां यतमानैः। इदानीं वदतु। शास्त्रसंरक्षणार्थं यतमानैः विद्वद्भिः महान् श्रमः क्रियते। उत्तमम्। अवगच्छति वा महोदय? आम्। So this will always follow the ling, vachan and vibhakti of the karta. Atra vidvadbihi, so it's a karmani prayogah, so tritiya vibhakti. Vidvadbihi mahan shramah kriyate. This is the sentence. Now कीदृशेन कीदृशैः विद्वद्भिः यतमानैः विद्वद्भिः। तो क्षम्यता महोदय, बोलो। तो आप यत्यमानैः नहीं आवे?
यत्यमानैः ના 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 કર્મણી છે આ કર્તા તો નથી થતું ને કર્મ જ્યારે થાય ત્યારે તમે એને યત્ય કરીને યક પ્રત્યય તમે કરી શકો કર્મણી अच्छा એટલે दिस इज नॉट अ कर्मणि प्रयोगः अच्छा आ तो अत्र कर्ता क्रियते इति शब्दस्य कर्मणि प्रयोगः अच्छा बरोबर हाँ इदानीं योधेषु कः श्रेष्ठः युध्यते युध्यते युध्यमानेषु योधेषु कः श्रेष्ठः उत्तमम् युध्यमानेषु योधेषु कः श्रेष्ठः उत्तमम् इदानीं वयं किञ्चित् कर्मणि शानचयोः शानचस्य अभ्यासं कुर्मः एतावता सर्व अभ्यासाः दीयन्ते एकं पूर्वं किञ्चित् एवम् एकः अभ्यासं कुर्मः यथा भिक्षुकः याचते तं धनिकः निन्दितवान् अत्र पश्यतु अत्र प्रथमा विभक्तौ अस्ति अत्र द्वितीया विभक्तौ अस्ति अस्य कथं करणीयम् अस्य प्रयोगः वाक्ययोजनं कथं करणीयम् याचमानं भिक्षुकं धनिकः निन्दितवान् उत्तमम् उत्तमं का उक्तवती संगीता उत्तमं भगिनी धन्यवादः छात्राः स्पर्धन्ते तेषु उत्साहः महान् अस्ति अन्य कोऽपि वदतु आशुतोष महोदय भवान् वक्तुम् इच्छति वा छात्राः स्पर्धन्ते तेषु उत्साहः महान् अस्ति अनम्यूट् भवन्तु महोदय एकनिमिषम् आशुतोष महोदय प्रयत्नं करोतु वर्धमानाः छात्राः अस्य अत्र द्वितीयवाक्यं पश्यतु तेषु का विभक्ति अत्र सप्तमी सप्तमी बहुवचनं तर्हि अत्रापि सप्तमी बहुवचनं करोतु स्पर्धमानेषु छात्रेषु उत्साहः महान् अस्ति उत्तमं so the first line first sentence will give what is the karta and what is the kriya padam to be made a shanach padam. So here it is a spardhante, it's a kriya padam. We have to convert that kriya padam to the shanach. Now because it is a kartari shanach, it will always qualify the karta. So who is the karta here? Chhatraha. Chhatraha is the karta. So we are getting chhatraha spardhamanaha. So we are getting two words. Now teshu. Now it denotes the saptami bahuvachanam. So we have to convert all chhatraha spardhamanaha in saptami bahuvachanam. Spardhamaneshu chhatreshu utsahah mahan asti. अस्तु इदानीं शिष्याः वन्दन्ते तान् गुरुः अनुगृह्णाति अहं वदामि वा महोदय भुवनेश्वरी वदतु वन्दमानान् शिष्यान् गुरुः अनुगृह्णाति उत्तमं वन्दमानान् शिष्यान् गुरुः अनुगृह्णाति उत्तमं कुमुदिनी भगिनी कृपया वदति वा रोगः वर्धते तस्मात् शिशुः क्षीणः कुमुदिनी भगिनी नित्या अस्ति वा महोदय वदामि वा नित्या वदति नित्या वदतु रोगः वर्धते तस्मात् शिशुः क्षीणः अस्ति अन्य कोऽपि वदतु जयलक्ष्मी वदामि वा जयलक्ष्मी वदतु रोग वर्धमानः रोगः
का विभक्ति पश्यतु अत्र तस्मात् का विभक्ति अत्र ओ पंचमी नपुंसकलिंग तस्मात् नपुंसकलिंग न लिंग न पंचमी विभक्ति पंचमी इदानीं पंचमी विभक्ति अत्र स्थापयतु वर्धमानात् वर्धमानात् रोगात् रोगः रोगः न वर्धमानात् रोगात् रोग वर्धमानात् रोग तस्मात् शिशुः आवश्यकं नास्ति when we are combining in the panchami vibhakti, the vibhakti we are taking in the first sentence, right? Vardhamanat rogat, then we don't require tasmat because we have already incorporating the fifth vibhakti. Yes. Vardhamanat rogat roga शिशुः क्षीणः. Yes, ma'am. उत्तमं. धन्यवादः महोदय. वन्दना PP3 वन्दना का अस्ति? आं महोदय. शत्रवः पलायन्ते त्रैः आक्रन्दनं कृतम्. पलायमानैः शत्रवः आक्रन्दनं कृतम्. पुनः एकवारं. पुनः एकवारं. सावधानेन वदतु. पलायमानैः शत्रवैः न शत्रु शब्द उकारांत शब्द पुल्लिंग. आम्. तस्य तृतीया विभक्ति शत्रुना. एकवचने नास्ति यतः शत्रवः अस्ति बहुवचने. शत्रुभिः. पलायमानैः शत्रुभिः आक्रन्दनं कृतम्. उत्तमं. पलायमानैः शत्रुभिः आक्रन्दनं कृतम्. सर्वे अवगन्तुं शक्नुवन्ति खलु? कुत्रापि क्लेशः अस्ति चेत् पृच्छन्तु. A meeting may add again in 5 minutes. You can please join again. Okay. कुतृणानि वर्धन्ते तेषाम् उत्पाटनं कारय. कुतृणानि वर्धन्ते तेषाम् उत्पाटनं कारय. का वदति? महोदय अहं प्रयत्नं करोमि. नित्या वदतु. वर्धमानः कुतृणानि तृणानि कस्मिन् लिङ्गे अस्ति? What is the linga here? प्रथम विभक्ति अस्ति. लिंग नपुंसक लिंग पुल्लिंग शब्द स्त्रीलिंग शब्द नपुंसक लिंग है तो इसमें भी क्या होगा? वर्धन्ते का क्या होगा शानच? वर्धमाना. माना होने से तो स्त्रीलिंग हो गया. तो हम लोग को नपुंसक लिंग करना है. क्या होगा? फल शब्दवत. अरे फलानी फलानी बोलो ना. इतना तो हमको थाली में परोस दिया. वर्धमानानि कुतृणानि. ये हम लोग को मिल गया. ठीक है. ठीक है. अब शांति से सोचो. ये कौन सी विभक्ति है? तेषाम. षष्ठी बहुवचन. तो हम लोग को इसका दोनों का हमको षष्ठी में करना पड़ेगा. What is the meaning of kutrani, Mahoday? Bad grass which are also self-growing, which will destroy the crop otherwise if you don't destroy them. Weeds. Yes. Weed. सत्या समझ में आ रहा बेटा? Yes, Mahoday. I only asked. कुतृणानि वर्धन्ते तेषाम् उत्पाटनं कारय. वर्धमानानि पुतृणानि. We are getting the first sentence. Now we have to convert that into the षष्ठी बहुवचन. षष्ठी क्या होगा फल शब्द का?
षष्ठी बहुवचनम फल शब्द फलानाम फलानाम। तो यहाँ पर क्या होना चाहिए? पुत्रूणानाम। पुत्रूणानाम। वर्धन्ते वर्धमान शब्द है, राम शब्द, या फिर वर्धमानम फल शब्द है, उसकी षष्ठी क्या होगी बहुवचन में? वर्धमानां वर्धमाना। पुत्रूणानां हम्म, उत्पाटनं कारय। उत्तमम। वर्धमानानां पुत्रूणानाम उत्पाटनम कारय। समझ में आया? हाँ। उत्तमम। श्येनाः डयन्ते तेभ्यः कुक्कुटशिशवः भीताः। श्येनाः डयन्ते तेभ्यः कुक्कुटशिशवः भीताः। नटराजन महोदय प्रयत्नं करोति वा? डयमानाः is the original word. So डयमानाः श्येनाः. So तेभ्यः is पंचमी बहुवचन. बहुवचनम. So डयमानेभ्यः शयनेभ्यः शेनेभ्यः कुक्कुटशिशवः भीताः। उत्तम। हाँ, अतिथयः भुञ्जते तेभ्यः दधि परिवेशय। महोदय I got it, huh? महोदय, thank you. अतिथयः भुञ्जते तेभ्यः दधि परिवेशय। का वदति? अनुभगिनी वदतु। महोदय, भुञ्जमानेभ्यः पुनः एकवारं भुञ्जमान भवति वा? भुञ्जते भुञ्जते भुञ्जाते भुञ्जते भुञ्जते भुञ्जानेभ्यः अतिथेभ्यः दधि परवेशय। हाँ, पुनः एकवारं ध्यानेन पश्यतु। पुनः एकवारं वदतु। भुञ्जानेभ्यः अतिथेभ्यः दधि परवेशय। अतिथिभ्यः दधि परिवेशय। उत्तमम्। फलानि लम्बन्ते तानि चित्वा आनय। मित्रं किञ्चित् महोदय। We have missed the ninth one. अहं वदामि। हाँ, वदतु। मित्रं I've got किञ्चित्। only 1 minute less, so we can just log out and log in again. Okay, I'm just closing the again. Okay.